जाता ओषधयो देवेभ्यस्तृयुगम् पुरा मन्दामि बभ्रूणामहगम् शतम् धामानि सप्त च शतम्बोऽमानि सहस्रमुतबोरुहः अथा शतक्रत्व योजमिमम् मे अगदम् कृता पुष्पावते प्रसोवते स्फलिनीरफला उत अश्वा इव सजित्परेर्वेरुधः पारयिष्णवः ओषधेरिति मातरस्तद्दो देवेरुपब्रुवे प्रपागंसि विघ्नतेरितरपश्चातयमानाः अश्वत्थेवो निषदनम् पर्णेवो वसतिः कृता गोपा जगित्किला सथ यत्सनवथपोरुषम् यदहम् वाजयन्निमा ओषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुराजीभगृभो यथा यदौषध यः सङ्गच्छन्ते राजानस्तमिताविव विप्रस्त उच्यतेऽभिजग्रक्षोहामि पचातनः निष्कृतिर्नामबमाताछा यो जग्रस्थसङ्कृती हि सराः पतत्रिणीष्टनयदामयति निष्कृता न्यावो अन्यामभत्त्वन्यान्यस्या उपावता ताः सर्वा ओषधयः संविधाना इदम् मे प्रावतावचः उच्छुष्मा ओषधीनाम् गावो गोष्ठादिवेरते धनगम् च निश्चन्ती नामात्मानम् तव पूरुष तिविश्वाः परिष्ठास्तेन इव व्रजमक्रमुः ओषधजः प्राचित्यभुर्गित्यम् तनुवागुम् रपः यास्त आतस्थुरात्मान्या आविशः परः परुः तास्ते यक्ष्मम् वि बाधन्तामुग्रो साकम् यक्ष्मप्रपतश्येन कि देविना साकम् वा तस्य भ्राज्या साकम् नश्च निहाकजा अश्वावतीगुम् सोमवती मोर्जयन्ति मुदोजसम् आवित्सि सर्वा ओषधीरस्मा अरिष्टतातये याः फलिनेर्या अफला अपुष्पायाश्च पुष्पिणेः बृहस्पतिप्रसूतास्ता नो मुञ्चन्तगृह्मसः या ओषधजस्तो वराज्ञेः प्रविष्टाः पृथिवी मनो तासाम् त्वमस्युत्तवा प्रणो जीवातवे सु वा अवपतम् तेरवदम् दिव ओषधयः परी जन् जीवमश्नवामहेन सरिश्चातिपूरुषः याश्चेदमुपशृण्वन्तिश्च दूरम् परागताः इह संगत्यतास्तर्वा अस्मै सम् मा वारिषत्खनिता यस्मै चाहम् खनामिवह विपच्चतुष्पदस्माकगम् सर्वमस्तनातुरम् ओषधजः सम्पदम् ते सोमेन सह राज्ञा ब्राह्मणस्तगम् राजम् पारयामसि ओ यम्बकम् यजामहे सुबन्धिम् पुष्पर्धनम् पूर्वारुपमिव बन्ध ृत्योक्षीयमामृतायम्बकं यजामहे सुबन्त्रिपुष्टिबन्धनं पूर्वारुकमिव बन्धनान् मृत्यो दुःक्षीयमा i right.